म् श्रीपरमात्मने नमः अदद्वितीयोऽध्यायः सञ्जय उवाच तदम् तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदम् वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच उतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यदुष्टमस्वर्गम् अकीलकृतिकरमर्जुन दैव्यमास्मदमपार्थ नैकत्वय्युपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तव अर्जुन उवाच कथम् भीष्महम् सङ्ख्ये द्रोणम् च मधुसूदन इशुभिः प्रतियोत्स्यामि गुरुनहत्वाहि गुरून हत्वा हि महानुभावान् श्रेयो भोक्तुम्भैक्षमपीहलोके हत्वार्थकामास्तु गुरूनिहैव भुञ्जीयभोगा नृधिरप्रसिद्धा न चैतद्विविद्मः कतरन्नो गरीयो यद्वाजयेमयदिवानो जयेयु ज्ञानेव हत्वा न ेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहदस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितम् ब्रूहितम् मे शिष्यस्तेऽहंशाधिमान् त्वाम् प्रपन्नम् न हि प्रपश्यामि ममामनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्यभूमावसपद्मृद्धम् राज्यम् सुराणामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषी केशम् के परन्तप नयोत्स्य इति गोविन्दम् उक्त्वा तु बभूवः तमुवाच ऋषी केशप्रहसन्निव भारत सेनयोर्वयोर्मध्ये वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्वं प्रज्ञावादांश्च भाषसे गतासू न गतासूश्च नानुशोचन्ति पण्डिताः नत्वेवाहम् जातुनासम् न त्वम् नेमे जनाधिपाः न चैव न भविष्यावः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारम् यौवनम् जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापाहिनो नित्या सांश्रिक्षस्वभारत यम् हि न व्यथयन्त्येते पुरुषम् पुरुषर्षभ समदुःखसुखम् कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तद्विद्धि येन सर्वमिदम् ततम् विनाशमव्ययस्यास्य न कश्चित्कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता अनाशिनो प्रमेयस्य तस्माद्युद्धस्वभारत यतेनम् वेत्ति हन्तारम् यश्चैनम् मन्यते हतम् उभौ तौ न विजानीतो नायम् हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायम् भूत्वा भूयः अजो नित्यशाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनम् नित्यम् यथेन अजमव्ययम् कथम् स पुरुषः पार्थकम् घातयति सांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनम् छिन्दन्ति शस्त्राणि नैनम् दहति पावकः न चैनम् क्लेदयन्त्यापो न शोषयति मारुतः अरच्छेद्योयमदाह्योऽयम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयम् सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवम् विदित्वैनम् नानुशोचितुमर्हसि अरदशैनम् नित्यजातम् नित्यम् वामन्यसे मृतम् तथापि त्वम् महाबाहो नैवम् शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवम् मृतस्य च तस्मादपरिहार्येऽर्थे न त्वम् शोचितुमर्हसि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनम् वेद चैव कश्चित् देही नित्यमवध्योऽयम् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानिनत्वम् शोषितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुद्धा श्रेयोऽन्यक्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनक्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमम् धर्म्यम् सङ्ग्रामम् न करिष्यसि ततः स्वधर्मम् कीर्तिम् च हित्वा पापमवाप्स्यसि अकीर्तिम् चापि भूतादिकथयिष्यन्ति देयाम् सम्भावितस्य चाकीर्ति मरणादतिरिच्यते भयाग्रहादुपरतम् मस्यन्ते त्वाम् महारथाः येषाम् च त्वम् बहुमतो भूत्वा यास्य राघवम् अवाच्यवादाश्च बहून् निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरम् किम् हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्षसे महि तस्मादुद्दिष्टकौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैवम् पापमवाप्स्यसि एषा तेर्भीता साङ्ख्ये बुद्धिर्योगे त्रिमाम् शृणु बुद्ध्यायुक्तो युक्तो यया पादकर्मबन्धम् प्रहास्यसि विक्रमनाशोस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि एकेह गुरुनन्दन बहुशाखायनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमाम् पुष्पिताम् वाचम् प्रवदन्त्यपि पश्चितः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदाम् क्रियाविशेषबहुलाम् भोगैश्वर्यगतिम् प्रति भोगैश्वर्यप्रसक्तानाम् तया पर्वचेतसा व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्माते सङ्गो स्वकर्मणि योगस्थः गुरुकर्माणि सङ्गम् त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योः समो भूत्वा समत्वम् योग उच्यते दूरेण ह्य वरम् कर्म बुद्धियोगाद्धनञ्जय बुद्धौ शरणमन्विच्च कृपणाः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजम् बुद्धियुक्ता हि फलम् त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः फलम् गच्छन्त्यनामयम् यदा ते मोहकलिलम् तदागन्तासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यतिनिश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किम् प्रभाषेत किमासीतव्रजेत किम् श्रीभगवानुवाच प्रति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्ततोच्यते दुःखेष्वनुविघ्नमनाः सुखेषु विगतः ीतरागभयक्रोधस्थित यः सर्वत्रा न विस्नेहस्तत्तप्राप्य शुभाशुभम् नाभिनन्दतितद्वेष्टितस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायम् कूर्मोऽङ्गानीव सर्वशः णीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषयाभिनिवर्तन्तेनः रसवर्जम् रसोऽप्यस्य परम् दृष्ट्वा निवर्तते यदतोऽहपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभम् मनः तानि सर्वाणि संयम्ययुक्त युक्ता मत्परः वशे हि अस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान्ू उपजायते ङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद्भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विहेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानाम् हानिरस्योपजायते प्रसन्नचेतसो ह्याश्रुबुद्धिप्रयवतिष्ठते नास्ति बुद्धिरयुक्तस्य नशायुक्तस्य भावना न चाभावयतः शान्ति अशान्तस्य कुतः सुतम् तदस्य हरति प्रज्ञाम् वायुर्नाभिराम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानिशा सर्वभूतानाम् तस्याम् जागर्ति संयमी यस्याम् जागर्ति भूता निशा निशा पश्यतो मुनेः आपूयमाणम् ट जलप्रदेष्टम् प्रविशन्ति यद्वत् तद्वत् प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहायता सर्वान् निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी पार्थ नयनाम् प्राप्य विमुह्यति स्थित्वास्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति हरिः ओम् श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम दिल्लीयोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः